रामचन्द्राय जनकराजमनोहराय मामकाभीष्टदाय महितमङ्गलम् लोकनायकाय मन्दः सदा सपोषणाय वानरादिविरुतसत्यराय मङ्गलम् चारुमेघरूपाय चन्दनादिचर्चिताय हारकटकशोभिताय भूरि मङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् देवकी सुपुत्राय देवदेवोत्तमाय अन्वजातगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजवाहनाय अतुलमङ्गलम् व्याङ्गुरमङ्गलं रूपाय विदितवेदान्तवेद्याय सुखचित्रकामिताय शुभ्रमङ्गलम् रामचासाय मृदुलहृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् रामचन्द्राय जनकराजमनोहराय मामकाभीष्टदाय महितमङ्गलम् महितमङ्गलं मङ्गलं मङ्गलम् अदक्कलं रामचन्द्राय कर्पूरम् आत्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसामोहनरूपाय पुण्यश्लोकाय मङ्गलं मङ्गलाशासनपरै मदाचार्यपुरोगमै गर्गैश्च पूरैराचार्यै सत्कृतायास्तु मङ्गलं नीलाचलनिवासाय नित्याय परमात्मने सुभद्राबलभद्राभ्यां जगन्नाथाय मङ्गलम् अद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेद्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वमङ्गल मांगल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते श्रीमन्नारायण नमोस्तुते।